श्रीगणेशाय नमः। श्रीकृष्णाय नमः। श्रीकृष्णस्तवः। देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतुः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवसङ्घास्तस्मै नमोऽग्निमिव विस्तृतवे स्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गताः स्मः। अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णं पूर्णात् परं तु परिपूर्णतमं नताः स्मः। मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांशकलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वां कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानं राधापतिं धरणियुर्दधनं दधामः। देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतुः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवसङ्घास्तस्मै नमोऽग्निमिव विस्तृतवे स्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गताः स्मः। अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णं पूर्णात् परं तु परिपूर्णतमं नताः स्मः। मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांशकलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादार
रजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वाम् कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतोः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवछन्दास्तस्मै नमोऽग्निमिव विस्तृतवे स्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायान शब्दौतनो विषयीकरोति तद्ब्रह्म पूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गतास्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांशकलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानं पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वाम् कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतोः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवछन्दास्तस्मै नमोऽग्निमिव विस्तृतवे स्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायान शब्दौतनो विषयीकरोति तद्ब्रह्म पूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गतास्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांशकलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि
यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वां कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतुः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवषण्डास्तस्मै नमोऽग्निमिव विस्तृतविस्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गतास्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांसकलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वां कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतुः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवषण्डास्तस्मै नमोऽग्निमिव विस्तृतविस्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गतास्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु
कल्पेषु चांसकलया स्ववपुर्बिभर्षि अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वाम् कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतोः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवषण्डास्तस्मै नमोऽग्निमिव विस्तृतविस्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गता स्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांसकलया स्ववपुर्बिभर्षि अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वाम् कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतोः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवषण्डास्तस्मै नमोऽग्निमिव विस्तृतविस्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तं शुद्धं परात्परतरं शरणं गता स्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य
सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांस कलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वाम् कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः देवावोचुः यज्जागरादिषु भवेषु परं ह्यहेतुः हेतुः स्विदस्य विचरन्ति गुणाश्रयेण नैतद्विसन्ति महदिन्द्रियदेवशङ्घास्तस्मै नमोऽग्निमिव विस्तृतविस्फुलिङ्गाः नैवेशितुं प्रभुरयं बलिनां बलीयान् मायानशब्दौतनो विषयीकरोति तद्ब्रह्मपूर्णममृतं परमं प्रशान्तम् शुद्धं परात्परतरं शरणं गतास्मः अंशांशकांशककलाद्यवतारवृन्दैः रावेशपूर्णसहितैश्च परस्य यस्य सर्गादयः किल भवन्ति तमेव कृष्णम् पूर्णात् परं तु परिपूर्णतमं नतास्मः मन्वन्तरेषु च युगेषु गतागतेषु कल्पेषु चांस कलया स्ववपुर्बिभर्षे अद्यैव धाम परिपूर्णतमं तनोसि धर्मं विधाय भुवि मङ्गलमातनोसि यद्दुर्लभं विशदयोगिभिरप्यगम्यं गम्यं द्रवद्भिरमलाशय भक्तियोगैः आनन्दकन्दचरतस्तव मन्दयानम् पादारविन्दमकरन्दरजो दधामः पूर्वं तथात्र कमनीयवपुस्मयं त्वाम् कन्दर्पकोटिशतमोहनमद्भुतं च गोलोकधामधिषणद्युतिमादधानम् राधापतिं धरणियुर्दधनं दधामः।